Govinda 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 Govinda. वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरम्। ॐ नमो समुद्रराजतनयायै నమో నమః. శుభోదయం. శుభాన్ని అందించేటువంటి చక్కని శ్రీ విశ్వావసు నామ సంవత్సరం, ఉత్తరాయణం, శిశిర ఋతువు, చక్కని ఫాల్గుణ మాసంలో కృష్ణపక్షంతో కూడినటువంటి శ్రేష్టమైన తృతీయ తిథిపూర్వకమైన శుక్రవారం నాడు అదిగో హైందవ సమయాన్ని అనుసరించి 9 గడియల 4 విఘడియల కాలంలో లౌకికమైన సమయాన్ని 10 గంటల 4 నిమిషాలను అదిగో అద్భుతంగా మాతృమూర్తి మంత్రమూర్తి శ్రేష్టమైనటువంటి మంత్రక్షేత్రమైనటువంటి తిరుచ్చుకనూరు దివ్యక్షేత్రవాసినిగా సుప్రసిద్ధమైనటువంటి శ్రీమతి పద్మావతి మాతృమూర్తి తమ యొక్క నిత్య తిరుకల్యాణోత్సవ విశేషాన్ని నిర్వహించుకుంటూ భక్త సంకల్పపూర్వకంగా కపింజలాది మహర్షుల చేత చక్కగా ఆరాధితమై అనుసరితమైనటువంటి శ్రేష్టమైన పాంచరాత్ర ఆగమ విధానాన్ని అనుసరించి అమ్మవారు తమ నిత్య తిరుకల్యాణోత్సవ విశేషాన్ని అందుకుంటూ సమస్త భక్తులను విశ్వాన్ని అనుగ్రహిస్తున్నటువంటి దివ్యమైన క్షణాలు. అమ్మా, నిరంతరం ఏ దేవదేవుని యొక్క దివ్య వక్షస్థలంలో కొలువున్నటువంటి దానివై సమస్తమైనటువంటి ప్రాణులకు సుఖాన్ని చక్కగా అందిస్తున్నావు. అటువంటి తల్లి విశ్వామరేంద్ర పద విభ్రమదానదక్షం ఆనందహేతురధికం మురవిద్విషోపి ఈశన్ నిషీదతు మయి క్షణమీక్షణార్థం. ఇందీవరోదర సహోదరమిందిరా యాహ. అమ్మవారిని ఎంతగానో ప్రార్థిస్తూ అదిగో వేదమంత్రయుతంగా దివ్యమైనటువంటి వేదమంత్ర పుష్పాలతో అదిగో చక్కగా ఆరాధిస్తూ ఉండగా అనుగ్రహిస్తున్నారు మాతృమూర్తి పద్మావతి. దైవీ స్వస్తిరస్తు నః స్వస్తిర్మానుషేభ్యః ఊర్ధ్వం జిగాతు భేషజం షన్నో అస్తు ద్విపదే షంచతుష్పదే. ఓం శాంతి శాంతి శాంతి. ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. యః why పవమానానాం అన్వారోహానిత్యనో ఆరోహాన్ విద్వాన్ యజతే అన్వితి పవమానాన్ ఏతి రోహతి నా పవమానేభ్యః అవేతి ఛిద్యతే. శేనః అసి గాయత్ర ఛంద ఇతి గాయత్ర ఛందః అన్వితి త్వా ఏతి రభే స్వస్తి మా సమితి పారయ. సుపర్ణ ఇతి సుపర్ణః అసి త్రిష్టుప్ ఛంద ఇతి త్రిష్టుప్ ఛందః అన్వితి త్వా ఏతి రభే స్వస్తి మా సమితి పారయ. సఘా అసి జగతి ఛంద ఇతి జగతి ఛందః అన్వితి త్వా ఏతి రభే స్వస్తి మా సమితి పారయ ఇతి ఆహ ఏతే why పవమానానాం అన్వారోహ ఇత్యను ఆరోహాః తాన్ యః ఏవం విద్వాన్ యజతే అన్వితి పవమానాన్ ఏతి రోహతి న పవమానేభ్యः అవేతి ఛిద్యతే. యः why పవమానస్య సంతతిమితి సంతతిం వేద సర్వం ఆయుః ఏతి న పురా ఆయుషः ప్రేతి నీయతే. పశుమానితి పశుమాన్ భవతి విందతే ప్రజామితి ప్రజాం పవమానస్య గ్రహాः గృహ్యంతే. అథ why అస్య ఏతే అగృహీతాः ద్రోణకలశ ఇతి ద్రోణకలశः ఆధవనీయ ఇత్య ఆధవనీయः పూతభృతితి పూతభృత్ తాన్ యత్ అగృహీత్వా ఉపాకుర్యాదిత్యుప ఆకుర్యాత్ పవమానం వీతి ఛిద్యాత్ తం విచ్ఛిద్యమానమితి విచ్ఛిద్యమానం అధ్వర్యోః ప్రాణ ఇతి ప్రాణః అనువీతి ఛిద్యేత ఉపయామ గృహీత ఇత్యుపయామ గృహీతः అసి ప్రజాపతయ ఇతి ప్రజాపతయే త్వా ఇతి ద్రోణకలశమితి ద్రోణకలశం అభీతి వృషేత్ ఇంద్రాయ త్వా ఇతి ఆధవనీయమిత్య ఆధవనీయం విశ్వేభ్యः త్వా దేవేభ్యः ఇతి పూతభృతమితి పూతభృతం పవమానం ఏవ తత్ సమితి తనోతి సర్వం ఆయుః ఏతి న పురా ఆయుషः ప్రేతి మీయతే. పశుమానితి పశుమాన్ భవతి విందతే ప్రజామితి ప్రజాం. త్రీణి వావా సవనాని అథ తృతీయం సవనం అవేతి లుంపంతి అనగుంషు కుర్వంతః ఉపాగుంషుమిత్యుపా అగుంషుం హుత్వా ఉపాగుంషు పాత్ర ఇత్యుపాగుంషు పాత్రే అగుంషుం అవాస్యేత్యవ అస్యాతం తృతీయ సవన ఇతి తృతీయ సవనే అపిసృజ్యేత్యపిసృజ్య అభీతి సునుయాత్ యత్ ఆప్యాయయతీత్య ఆప్యాయయతి తేన అగుంషుమదిత్యగుంషుమత్ యత్ అభిషునోతీత్యభిసునోతి తేన ऋजीषि సత్వాని ఏవ తత్ సవనాని అగుంషుమంतीत्यగుंशुमन्ति शुक्रवन्तीति शुक्रवन्ति समावद्वीर्याणीति समावत् वीर्याणि करोति द्वौ समुद्रौ वितताविति विततौ अजूर्यौ पर्यावर्तेते इति परि आवर्तेते जठरा इवापादा आहातयोः पश्यन्तः अतीति यन्ति अन्यम् अपश्यन्तः सेतुना अतीति यन्ति अन्यं द्वे इति द्रधसि इति सतति इति सातति वस्ते एकः केशी विश्व भुवनानि विद्वान् तिरोधायेति तिरहाधाय एति असितं वसानः शुक्रम् एति दत्ते अनुहायेत्यनुहाय जार्यै देवाः वै यत् यज्ञे अकुर्वत तत्। असुराः अकुर्वत ते देवाः एतं महायज्ञमिति महायज्ञम् अपश्यन् तम् अतन्वत अग्निहोत्रमित्यग्निहोत्रम् व्रतम् अकुर्वत तस्मात् द्विव्रत इति द्विव्रतः स्यात् द्विहिः अग्निहोत्रमित्यग्निहोत्रम् जुह्वति पौर्णमासमिति पौर्णमासं यज्ञम् अग्निशोमीयमित्यग्निसोमीयम् पशुम् अकुर्वत दार्श्यं यज्ञम् आग्नेयं पशुम् अकुर्वत वैश्वदेवमिति वैश्वदेवम् प्रातः सवनमिति प्रातः सवनम् अकुर्वत वरुणप्रघासानिति वरुणप्रघासान् माध्यन्दिनं सवनम् साकमेधानिति साकमेधान् पितृयज्ञमिति पितृयज्ञं त्र्यम्बकानिति त्र्यम्बकान् तृतीयसवनमिति तृतीयसवनम् अकुर्वत तम् एषाम् असुराः यज्ञम् अन्ववाजिगागं सन्नित्यनो अवाजिगागं सन् तं न अन्ववायन्नित्यनो अवायन् ते अब्रुवन् अध्वर्तव्याः वै इमे देवाः अभूवन् इति तत् अध्वरस्य अध्वरत्वमित्यध्वरत्वम् ततः देवाः अभवन् परेति असुराः यः एवं विद्वान् सोमेन यजते भवति आत्मना परेति अस्य भ्रातृव्यः भवति। परिभूरिति परिभूः अग्निं परिभूरिति परिभूः इन्द्रं परिभूरिति परिभूः विश्वान् देवान् परिभूरिति परिभूः मां सह ब्रह्मवर्चसेनेति ब्रह्मवर्चसेन सह नः पवस्व शं गवे एषं जनाय शं अर्वते शं राजन् ओषधीभ्य इत्योषधीभ्यः अच्छिन्नस्य ते रयिपत इति रयिपते सुवीर्यस्येति सुवीर्यस्य राजः पोषस्य ददितारः स्याम तस्या मे एरास्व तस्या ते भक्षीय तस्या ते इदम् उदिति मृजे प्राणायेति प्राणाय मे वर्चोदा इति वर्चः दाः वर्चसे पवस्व अपानायेत्यपानाय व्यानायेति विअनाय वाचे दक्षक्रतुभ्यामिति दक्षक्रतुभ्यां चक्षुर्भ्यामिति चक्षुभ्यां मे वर्चोदाविति वर्चः दौ वर्चसे पवेथां श्रोत्राय आत्मने अङ्गेभ्यः आयुषे वीर्याय विष्णोः इन्द्रस्य विश्वेषां देवानां जठरम् असि वर्चोदा इति वर्चः दाः मे वर्चसे पवस्व कः असि कः नाम कस्मै त्वा आकाय त्वा अयं त्वा सोमेन अतितृपं यं त्वा सोमेन अमीमदम् सुप्रजा इति सुप्रजाः प्रजयेति प्रजया भूयासं सुवीर इति सुवीरः वीरैः सुवर्चा इति सुवर्चा आह वर्चसा सुपोष इति सुपोषः पोषैः विश्वेभ्यः मे रूपेभ्यः वर्चोदा इति वर्चः दाः वर्चसे पवस्व तस्या मे एरास्व तस्या ते भक्षीया तस्या ते इदम् उदिति मृजे बुभूषन् अवेति ईक्षेत एषः वै पात्रियः प्रजापतिरिति प्रजापतिः यज्ञः प्रजापतिरिति प्रजापतिः तम् एव तर्पयति सः एनं तृप्तः भूत्या अभीति पवते ब्रह्मवर्चस काम इति ब्रह्मवर्चसा कामः अवेति ईक्षेत एषः वै पात्रियः प्रजापतिरिति प्रजापतिः यज्ञः प्रजापतिरिति प्रजापतिः तम् एव तर्पयति सः एनं तृप्तः ब्रह्मवर्चसेनेति ब्रह्मवर्चसेन अभीति पवते आमयावी अवेति ईक्षेत एषः वै पात्रियः प्रजापतिरिति प्रजापतिः यज्ञः प्रजापतिरिति प्रजापतिः तम् एव तर्पयति सः एनं तृप्तः आयुषा अभीति पवते अभिचरन्नित्यभिचरन् अवेति ईक्षेत एषः वै पात्रियः प्रजापतिरिति प्रजापतिः यज्ञः प्रजापतिरिति प्रजापतिः तम् एव तर्पयति सः एनं तृप्तः प्राणापानाभ्यामिति प्राणा अपानाभ्यां वाचः दक्षक्रतुभ्यामिति दक्षक्रतुभ्यां। चक्षुभ्यामिति चक्षुभ्यां श्रोत्राभ्याम् आत्मनः अङ्गेभ्यः आयुषः अन्तः एति ताजक् प्रेति धन्वति। स्भ्यः स्वस्तिः विघन इति विघनः स्वस्तिः परशुः वेदिः परशुः नः स्वस्तिः यज्ञियाः यज्ञकृत इति यज्ञकृतः स्थाते मा अस्मिन् यज्ञे उपेति ह्वयध्वम् उपेति मा आद्या वा पृथिवी इति द्या वा पृथिवी ह्वयेताम् उपेति आस्ताव इत्या आस्तावः कलशः सोमः अग्निः उपेति देवाः उपेति यज्ञः उपेति मा आहोत्र आह उपहव इत्युपहवे ह्वयन्ताम् नमः अग्नये मखघ्न इति मखाघ्ने मखस्य मा आयशः अर्यात् इति आहवनीयमित्या आहवनीयम् उपेति तिष्ठते यज्ञः वै मखः। यज्ञं वासः तत् अहन् तस्मै एव नमस्कृत्येति नमः कृत्या सतः प्रेति सर्पति आत्मनः अनार्त्यै नमः रुद्राय मखघ्न इति मखाघ्ने नमस्कृत्येति नमः कृत्या मा पाहि इति आग्नि इध्रमित्याग्नि इध्रं तस्मै एव नमस्कृत्येति नमः कृत्या सतः प्रेति सर्पति आत्मनः अनार्त्यै नमः इन्द्राय मखघ्न इति मखाघ्ने इन्द्रियं मे वीर्यं मा निरिति वधिः इति होत्रियम् आशिषमित्या आशिषम् एव एताम् एति शास्ते इन्द्रियस्य वीर्यस्य अनिर्घातायेत्यनिः घाताय याः वै देवता आह सदसि आर्तिम् अर्पयन्तीत्या अर्पयन्ति यः ताः विद्वान् प्रसत्पतीति प्रसत्पति न सदसि आर्तिम् एति ऋच्छति नमः अग्नये मखघ्न इति मखाघ्ने इति आह एताः वै देवता आह सदसि आर्तिम् एति अर्पयन्ति ताः यः एवं विद्वान् प्रसर्पतीति प्रसर्पति न सदसि आर्तिम् एति ऋच्छति दृढे इति स्थः शिथिरे इति समीचि इति मा अगंहसः पातम् सूर्यः मा देवः दिव्यात् अगंहसः पातु वायुः अन्तरिक्षात् अग्निः पृथिव्याः यमः पितृभ्य इति पितृभ्यः सरस्वती मनुष्येभ्यः देवी इति द्वारौ मा समिति ताप्तं नमः सदसे नमः सदसः पतये नमः सखीनां पुरोगाणामिति पुरः गानां चक्षुषे नमः दिवे नमः पृथिव्यै अहे दैधिषव्या उदिति अतः तिष्ठ अन्यस्य सदने सीदायः अस्मत् पाकतर इति पाकतरः उदिति निवत इति निवतः उदिति उद्वत इत्युत्वतः च गेशं पातं मा द्यावा पृथिवी इति द्यावा पृथिवी अद्या अह्नः सदः वै प्रसर्पन्तमिति प्रसर्पन्तं पितरः अनुप्रेति सर्पन्ति ते एनम् ईश्वराः हिगंसितोः सदः प्रसर्प्येति प्रसृप्य दक्षिणार्धमिति दक्षिण अर्धं परेति ईक्षेत एति अगन्ता पितरः पितृमानिति पितृमान् अहं युष्माभिः भूयासं सुप्रजस इति सुप्रजसः मया यूयं भूयास्त इति तेभ्यः एव नमस्कृत्येति नमः कृत्य सदः प्रेति सर्पति आत्मनः अनार्त्यै भक्ष एति हि मा एति विष दीर्घायुत्वायेति दीर्घायुत्वाय शन्तनुत्वायेति शन्तनुत्वाय राजः पोषाय वर्चसे सुप्रजास्त्वायेति सुप्रजाः त्वाय एति हि वसो इति पुरो वसो इति पुरः वसो प्रियः मे हृदः असि अश्विनोः त्वा बाहुभ्यामिति बाहुभ्यां सख्यासं नृचक्षसमिति नृचक्षसं त्वा देवा सोम सुचक्षा इति सुचक्षा आह अवेति खेशं मन्द्रा अभिभूतिरित्यभिभूतिः केतुः यज्ञानां वाक् जुषाना सोमस्य तृप्यतो मन्द्रा स्वर्वाचीति सु अर्वाची अदितिः अनाहतशीर्ष्णीत्यनाहतशीर्ष्णी वाक् जुषाना सोमस्य तृप्यतो एति इहि। विश्वचर्षण इति विश्वाचर्षणे शम्भूरिति शम्भोः मयोभूरिति मयः भूः। ఓం నమో సముద్రరాజతనయాయై నమో నమః. చక్కని మంత్రక్షేత్రం తిరుచుకనూరు దివ్యక్షేత్రం నుంచి సాగుతున్నటువంటి చక్కని అందమైనటువంటి అమ్మవారి కళ్యాణోత్సవం తిరుకళ్యాణోత్సవంలో భాగంగా అదిగో అంగరంగ వైభోగంగా అద్భుత సౌందర్యంతో సప్తగిరి సుందర సార్వభౌముడు కీర్తిముఖం ప్రకాశిస్తూ ఉండగా తాము సమస్తమైనటువంటి ప్రాణులకు సుఖాన్ని కలిగిస్తూ మాతృమూర్తి స్వామివారి యొక్క సంకల్పాన్ని అనుసరించి అన్ని విధాలుగా తాము తమ యొక్క ధర్మాచరణ కార్య విశేషంలో స్వామివారికి చక్కగా చేదోడు వాదోడుగా ఉంటూ భక్త సంరక్షణ బాధ్యతలో తాను పాలు పంచుకుంటున్నటువంటి క్షణాలు. విశ్వానికంతా కూడా నాయకుడైనటువంటి భగవాను యొక్క ఆదేశానుసారం ధర్మాధికారిగా దేవేంద్రుడు మొదలైనటువంటి దేవతలు వారి యొక్క పదవి విశేషాలు ఎవరి యొక్క దాన ఫలంగా ఎవరి యొక్క దివ్యమైన కరుణాకటాక్షంగా భాసిస్తోందో అటువంటి మాతృమూర్తి సాక్షాత్తు మురవిద్దుషు మురశత్రువైనటువంటి మురుడనే రాక్షసునికి బద్ధ విరోధి అయిన భగవానునికి కూడా ఆనందాన్ని కలిగిస్తూ అదిగో मा मे एहार्दि त्विषा वधीः वृषणे शुष्माया आयुषे वर्चसे वसुमद्गणस्येति वसुमत् गणस्य सोमा देवा ते मतिविद इति मतिविदः। प्रातः सवनस्येति प्रातः सवनस्य गायत्र छन्दस इति गायत्रा छन्दसः इन्द्रपीतस्येतीन्द्रपीतस्य नराशगंसपीतस्येति नराशगंसपीतस्य पितृपीतस्येति पितृपीतस्य मधुमत इति मधुमतः उपहूतस्येत्युपहूतस्य उपहूत इत्युपहूतः भक्षयामि रुद्रवद्गणस्येति रुद्रवत् गणस्य सोमा देवा ते मतिविद इति मतिविदः। माध्यन्दिनस्य सवनस्य त्रिष्टुप् छन्दस इति त्रिष्टुप् छन्दसः इन्द्रपीतस्येतीन्द्रपीतस्य नराशगंसपीतस्येति नराशगंसपीतस्य पितृपीतस्येति पितृपीतस्य मधुमत इति मधुमतः उपहूतस्येत्युपहूतस्य उपहूत इत्युपहूतः भक्षयामि आदित्यवद्गणस्येत्यादित्यवत् गणस्य सोमा देवा ते मतिविद इति मतिविदः। तृतीयस्य सवनस्य जगति छन्दस इति जगति छन्दसः इन्द्रपीतस्येतीन्द्रपीतस्य नराशगंसपीतस्येति नराशगंसपीतस्य पितृपीतस्येति पितृपीतस्य मधुमत इति मधुमतः उपहूतस्येत्युपहूतस्य उपहूत इत्युपहूतः भक्षयामि एति प्यायस्व समिति एतु ते विश्वतः सोमा वृष्णियं भवाजस्य संगथ इति संगथे हिन्वा मे गात्रा हरिव इति हरिवः गणान् मे वीति तीतृषः शिवः मे सप्तऋषीनिति सप्तऋषीन् उपेति तिष्ठस्व मा मे अवाङ् नाभिम् अतीति गाः अपामा सोमम् अमृता आह अभूमा अदर्श्मा ज्योतिः अविदामा देवान् किम् अस्मान् कृणवत् अरातिः किम् ऊधूर्तिः अमृतामर्त्यस्य यत् मे आत्मनः मिन्दा अभूत् अग्निः तत् पुनः एति अहाः जातवेदा इति जातवेदाः विचर्षणिरिति विचर्षणिः पुनः अग्निः चक्षुः अदात् पुनः इन्द्रः बृहस्पतिः पुनः मे अश्विना आयुवं चक्षुः एति धत्तम् अक्ष्योः इष्टयजुष इति इष्टयजुषः ते देव सोम स्तुतस्तोमस्येति स्तुता स्तोमस्य शस्तोक्थस्येति शस्तोक्थस्येति शस्त उक्थस्य। हरिवत इति हरिवतः इन्द्रपीतस्येतीन्द्रपीतस्य मधुमत इति मधुमतः उपहूतस्येत्युपहूतस्य उपहूत इत्युपहूतः भक्षयामि आपूर्या इत्या आपूर्या आहास्था एति मा आपूरयत प्रजयेति प्रजया च धनेन च एतत् ते एतत् ये च त्वाम् अन्विति एतत् ते पितामह प्रपितामहेति प्रपितामह ये च त्वाम् अन्विति अत्र पितरः यथा भागमिति यथा भागम् मन्दध्वम् नमः वः पितरः रसाय नमः वः पितरः सुष्माय नमः वः पितरः जीवाय नमः वः पितरः स्वधाय इति स्वाधायै नमः वः पितरः मन्यवे नमः वः पितरः घोराय पितरः नमः वः ये एतस्मिन् लोके स्थ युष्मान् ते अन्विति ये अस्मिन् लोके मां ते अन्विति ये एतस्मिन् लोके स्थ यूयं तेषां वसिष्ठाः भूयास्त ये अस्मिन् लोके अहं तेषां वसिष्ठः भूयासम् प्रजापत इति प्रजापते नात्वत् एतानि अन्यः विश्वा जातानि परीतिता बभूव यत्कामा इति यत् कामाः ते जुहुमः तत् नः अस्तु वयं स्यामापतयः रयीणाम् देवकृतस्येति देवाकृतस्य एन सह अवयजनमित्यवायजनम् असि मनुष्यकृतस्येति मनुष्याकृतस्य एन सह अवयजनमित्यवायजनम् असि पितृकृतस्येति पितृकृतस्य एन सह अवयजनमित्यवायजनम् असि अप्स्वित्यपूसो धौतस्य सोमा देवा ते नृभिरिति नृभिः सुतस्य इष्टयजुष इति इष्टायजुषः स्तुतस्तोमस्येति स्तुता स्तोमस्य शस्तोत्थस्येति शस्त उक्थस्य यः भक्षः अश्वसनिरित्यश्वासनिः यः गोसनिरिति गोसनिः तस्य ते पितृभिरिति पितृभिः भक्षं कृतस्येति भक्षं कृतस्य उपहूतस्येत्युपहूतस्य उपहूत इत्युपहूतः भक्षयामि। महीनां पयः असि विश्वेषां देवानां तनूः हृद्यासम् अद्या पृषतीनां ग्रहं पृषतीनां ग्रहः असि विष्णोः हृदयम् असि एकम् ईशा विष्णुः त्वा अनुवीति चक्रमे भूतिः दद्धा घृतेन वर्धताम् तस्य मा इष्टस्य वीतस्य द्रविणम् एति गम्यात् ज्योतिः असि वैश्वानरं पृश्नियै दुग्धं यावती इति द्यावा पृथिवी इति द्यावा पृथिवी महित्वेति महित्वा यावत् च सप्त सिन्धवः वितस्थुरिति वितस्थुः तावन्तम् इन्द्र ते ग्रहं सह ऊर्जा गृह्णामि अस्त्रतम् यत् कृष्णशकुन इति कृष्णाशकुनः पृषदाज्यमिति पृषत् आज्यम् अवमृषेदित्यवमृषेत् शूद्राः अस्या प्रमायुका इति प्रमायुकाः स्युः यत् श्वा अवमृषेदित्यवमृषेत् चतुष्पाद इति चतुः पादः अस्य पशवः प्रमायुका इति प्रमायुकाः स्युः यत् स्कन्दे एते यजमानः प्रमायुक इति प्रमायुकः स्यात् पशवः वै पृषदाज्यमिति पृषत् आज्यम् पशवः वै एतस्य स्कन्दन्ति यस्य पृषदाज्यमिति पृषत् आज्यम् स्कन्दति यत् पृषदाज्यमिति पृषत् आज्यम् पुनः गृह्णाति पशून् एव अस्मै पुनः गृह्णाति प्राण इति प्राणः वै पृषदाज्यमिति पृषत् आज्यम् प्राण इति प्राणः वै एतस्य स्कन्दति यस्य पृषदाज्यमिति पृषत् आज्यं स्कन्दति यत् पृषदाज्यमिति पृषत् आज्यं पुनः गृह्णाति प्राणमिति प्राणम् एव अस्मै पुनः गृह्णाति हिरण्यम् अवधायेत्यवधाय गृह्णाति अमृतं वै हिरण्यं प्राण इति प्राणः पृषदाज्यमिति पृषत् आज्यम् अमृतम् एव अस्य प्राण इति प्राणे दधाति शतमानमिति शतमानं भवति शतायुरिति शता आयुः पुरुषः शतेन्द्रिय इति शता इन्द्रियः आयुषि एव इन्द्रिये प्रतीति तिष्ठति अश्वम् अवेति घ्रापयति प्राजापत्य इति प्राजापत्यः वै अश्वः प्राजापत्य इति प्राजापत्यः प्राण इति प्राणः। स्वात् एव अस्मै योनेः प्राणमिति प्राणं निरिति विमीते वीति वै एतस्य यज्ञः छिद्यते यस्य पृषदाज्यमिति पृषत् आज्यं स्कन्दति वैष्णव्या च पुनः गृह्णाति यज्ञः वै विष्णुः यज्ञेन एव यज्ञं समिति तनोति। देवा सवितः एतत् ते प्रेति आहा तत् प्रेति च सुवा प्रेति च यजा बृहस्पतिः ब्रह्मा आयुष्मत्याः ऋचः मा आगाता तनूपादिति तनूपात् साम्नः सत्याः वः आशिष इत्या आशिषः सन्तो सत्याः आकूतय इत्याकूतयः ऋतं च सत्यं च वदता स्तुता देवस्य सवितुः प्रसव इति प्रसवे स्तुतस्य स्तुतम् असि ऊर्जं मह्यं स्तुतं दुहाम् एति मा स्तुतस्य स्तुतं गम्यात् शस्त्रस्य शस्त्रम् असि ऊर्जं मह्यं शस्त्रं दुहाम् एति मा शस्त्रस्य शस्त्रं गम्यात्। इन्द्रियावन्त इति इन्द्रियावन्तः वनामहे धुक्षीमहि प्रजामिति प्राजाम् इषं सा मे सत्या आशीरित्या आशीः देवेषु भूयात् ब्रह्मवर्चसमिति ब्रह्मवर्चसं मा एति गम्यात् यज्ञः बभूव सः एति बभूव सः प्रेति जज्ञे सः वावृधे सः देवानाम् अधिपतिरित्यधिपतिः बभूव सः अस्मान् अधिपतीनित्यधिपतीन् करोतु वयं श्यामापतयः रयीणां यज्ञः वा वै। ॐ संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् सङ्कल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लुप्तं क्लुप्तं श्रेयो वसीय आयत् सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानातपग्स्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः। లక్ష్మీనారాయణులే లలనయు నీవును లక్ష్మీ కళ్యాణము లీలతో పాడెదమిదనేము పాడెదమిదనేము. మాటలు మీకిద్దరికీ మదన మంత్రములు మేటి తలబాలు మీలో మించు నవ్వులు. మాటలు మీకిద్దరికీ మదన మంత్రములు మేటి తలబాలు మీలో మించు నవ్వులు. కాటమైన పులకలు కప్పుర వసంతాలు ఘాటమైన పులకలు కప్పుర వసంతాలు నీటున పెండ్లి ఆడరయ్యా నెరవేరే మీకును లక్ష్మి కళ్యాణము లీలతో పాడెదమిదనేము లక్ష్మీనారాయణులే లలనయు నీవును లక్ష్మీ కళ్యాణము లీలతో పాడెదమిదనేము పాడెదమిదనేము. కౌగిలి కౌగిలి మీకు కందువ పెండ్లి చవికే పాగిన కోరికలే పావకోళ్ళు. కౌగిలి కౌగిలి మీకు కందువ పెండ్లి చవికే పాగిన కోరికలే పావకోళ్ళు. ఆగిన శ్రీ వెంకటేశ అలమేల్ మంగ నీవు ఆగిన శ్రీ వెంకటేశ అలమేల్ మంగ నీవు వీగక పెండ్లి ఆడవయ్యా వేడుకాయ నీకును లక్ష్మి కళ్యాణము లీలతో ఆడెదమిదనేము లక్ష్మీనారాయణులే లలనయు నీవును లక్ష్మీ కళ్యాణము లీలతో ఆడెద ఆయుష్మత్యాः రుచः मा ఆగాత తనూపాదితి తనూపాత్ సామ్నः సత్యాः వह ఆశిష ఇత్యా ఆశిషः సంతో సత్యాः ఆకూతయ ఇత్యాకూతయः ఋతం చ సత్యం చ వదత స్తుతా దేవస్య సవితుः ప్రసవ ఇతి ప్రసవే స్తుతస్య స్తుతం అధి ఊర్జం మహ్యం స్తుతం दुहाम् ఏతి मा स्तुतस्य स्तुतं गम्यात् शस्त्रस्य शस्त्रम् असि ऊर्जं मह्यं शस्त्रं दुहाम् एति मा शस्त्रस्य शस्त्रं गम्यात् इन्द्रियावन्त इति इन्द्रियावन्तः वनामहे धुक्षीमहि प्रजामिति प्रजाम् इषं सा मे सत्या आशीरित्या आशीः देवेषु भूयात् ब्रह्मवर्चसमिति ब्रह्मवर्चसं मा एति गम्यात् यज्ञः बभूव सः एति बभूव सः प्रेति जज्ञे सः वावृधे। ॐ यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सत्त्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति। ॐ नारायणाय विद्महे वासुदेवाय धीमहि। तन्नो विष्णुः प्रचोदयात् स्वाहा। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा। అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ తమ్మిగింత నలరు కొమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ తమ్మిగింత నలరు కొమ్మ ఓయమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ తమ్మిగింత నలరు కొమ్మ ఓయమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ తమ్మిగింత నలరు కొమ్మ తమ్మిగింత నలరు కొమ్మ. నీరిలోన తల్లడించి నీకే తల వంచి నీరి కింద పులకించి నీరమణుండు నీరిలోన తల్లడించి నీకే తల వంచి నీరి కింద పులకించి నీరమణుండు గోరి కొన చెమరించి కోపమే పచరించి గోరి కొన చెమరించి కోపమే పచరించి సారెకు నీ అలుకయిటే సాలించవమ్మా గోరి కొన చెమరించి కోపమే పచరించి సారెకు నీ అలుకయిటే సాలించవమ్మా అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ తమ్మిగింత నలరు కొమ్మ ఓయమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ తమ్మిగింత నలరు కొమ్మ తమ్మిగింత నలరు కొమ్మ. నీకుగానే చెయ్యి చాచి నిండా కోపము రేచి మేకొని నీ విరహాన మేను వెంచిని నీకుగానే చెయ్యి చాచి నిండా కోపము రేచి మేకొని నీ విరహాన మేను వెంచిని ఈ కడాకడి సతుల హృదయమే పెరరేచి ఈ కడాకడి సతుల హృదయమే పెరరేచి ఆకు మడిచియనైన ఆనతీయవమ్మా ఈ కడాకడి సతుల హృదయమే పెరరేచి ఆకు మడిచియనైన ఆనతీయవమ్మా అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ తమ్మిగింత నలరు కొమ్మ ఓయమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ తమ్మిగింత నలరు కొమ్మ తమ్మిగింత నలరు.